परिचयार्थं तिवारी महोदयं निवेदयामि यत् आगत्य स्वागतं कुर्युः। सर्वेभ्यो नमो नमः। मूकं करोति वाचालं ध्वनि श्रूयते। रजनी ध्वनि श्रूयते। श्रूयते। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। ध्यात्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमिगपराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पंचवक्त्रं त्रिनेत्रं। नमः सभायै। विश्व संस्कृत सप्ताह पर्वणि आयोज्यमाने विश्व प्रतिनिधि भाषासु संस्कृतस्य वैभवम् इति विषयोपरि अद्य येषाम् अभ्यागतानां सान्निध्यम् अस्माभिः प्राप्यते तेषां स्वागतार्थम् अहं समुपस्थितोऽस्मि। डॉक्टर मदन मोहनः महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य वेद विभागीयः सहायकाचार्यः। सर्वप्रथमम् अद्य येषां विशिष्टं व्याख्यानम् अस्माभिः श्रोष्यते ते सन्ति श्रीमन्तः श्रीशः देवपुजारी महोदयाः। इमे सम्प्रति संस्कृत भारत्याः अखिल भारतीय महामंत्री पदस्य महत्वपूर्ण दायित्वं निर्वहन्तः सन्ति। शिक्षा दृष्ट्या एतेषां या योग्यता वर्तते तेषाम् अत्र कथनम् आवश्यकं। यन्त्रशास्त्रे अर्थशास्त्रे च स्नातक उपाधि लब्ध्वा संस्कृत विषयम् अवलम्ब्य स्नातकोत्तर परीक्षापि उत्तीर्णाः सन्ति। संस्कृताय सर्वस्वं समर्पयन् अष्टाधिक-द्विसहस्रतमात् वर्षात् संस्कृत भारत्याः पूर्णकालिकं जीवनं स्वीकुर्वन्तः सततं संस्कृतस्य प्रचार प्रसारे सन्नद्धाः सन्ति। इमे लेखन क्षेत्रे विविधासु पत्रिकासु अंग्रेजी हिंदी मराठी संस्कृत भाषा माध्यमेन स्वविचारान् प्रकाशनं कारितवन्तः। विविधेषु देशेषु संस्कृत कार्यार्थं प्रवासोऽपि अनेन एतैः कृतं। साम्प्रत्यपि अमेरिका कनाडा इत्यनयोः देशयोः प्रभारी रूपेण कार्यं पश्यन्तः सन्ति। एतादृशानां महतां संस्कृतानुरागिणां समाजसेविनां कार्यक्रमेऽस्मिन् वाक्यपुष्पैः हार्दं स्वागतं करोमि। कथ्यते न काचिद् भावना भक्ति न काचिद् साधना शक्ति परम श्रद्धा सुअंजलिभिः त्वदीयं स्वागतं कुर्मः। अतः परं सारस्वततिथयः डॉक्टर सुनील के.एस. महोदयाः अस्माकं सम्मुखे समुपस्थिताः सन्ति। एतेषां कार्यक्रमेऽस्मिन् हार्दं स्वागतं करोमि। इमे जैन महाविद्यालयस्य संस्कृत विभागाध्यक्ष पदे विराजमानाः सन्ति। अथ च कन्नड़ भाषा स्वीकृत्य इमे स्वविचारान् अस्माकं पुरतः उपस्थापयिष्यन्ति। भवतां सान्निध्यं प्राप्य वयं कृतकृत्याः स्मः। अतः भवतामपि हार्दं स्वागतम्। तदनन्तरम् अस्य
तदनन्तरम् आमन्त्रित विद्वत्सु डॉक्टर रामकेश्वर तिवारी महोदयाः अपि मन्ये अस्माभिः सह सन्नद्धाः सन्ति। इमे संस्कृत महाविद्यालय खुरखुरा गया बिहारतः सन्ति। सहायकाचार्य पदमलङ्कुर्माणः। एतेषामपि कार्यक्रमेऽस्मिन् अहं हार्दं स्वागतं करोमि। एतस्मिन्नेव क्रमे श्री रूबल पाल महोदयाः बंगाली विषये बंगाली भाषोपरि स्वविचारान् उपस्थापयिष्यन्ति। एतेषामपि कार्यक्रमेऽस्मिन् वाक्पुष्पैः स्वागतं विनिवेद्य श्रोत्री गणाः ये युक्ताः सन्ति तेभ्यः अपि हार्दं स्वागतं कुर्वन् प्रत्यक्ष परोक्ष रूपेण ये अस्मिन् कार्यक्रमे सन्नद्धाः सन्ति तेषां सर्वेषां पौनः पुण्येन स्वागतं कुर्वन् स्ववाचाम् अत्रैव विरमामि। नमो नमः। बहु बहु धन्यवादः महोदय। अधुना वयं हिमाचल प्रदेश सर्वकारस्य माननीय शिक्षा मंत्री श्रीमान गोविंद सिंह ठाकुर महोदयेन प्रेषितं लघुचलचित्र संदेशं पश्यामः। एतदर्थम् अहं डॉक्टर बिपिन महोदयं निवेदयामि यत् चलचित्रं दर्शयतु। तत्रादौ कार्यक्रमस्य प्रारंभे मंगलाचरणं शतवारं प्रणमामस्त्वां वीणाधरे नमामस्त्वां वीणाधरे नमामस्त्वां। संस्कृत वीक, वर्ल्ड संस्कृत वीक सेलिब्रेशन, संस्कृत विश्व संस्कृत वासरस्य आचरणं अस्माभिः सर्वैरपि कर्तव्यं। Let us all together celebrate this Sanskrit week, World Sanskrit Week. That was the intention, and the initiation was done by our own beloved friend Dr. Bipin Kumar Jha. Now I deem it a pleasure in inviting Dr. Bipin Kumar Jha to welcome the guests and gathering, as well to deliver the concept note of this World Sanskrit Week celebration. नमस्सभाभ्यः सभापतिभ्यश्च अद्यारभ्य सप्ताहपर्यन्तं प्रचार्यमाने अस्मिन् कार्यक्रमे भवतीनां च स्वागतं व्याहरामः। कार्येण शोधस्य सम्यक् रूपेण परिपालनं भवेत् इत्यस्मिन् सन्दर्भे चर्चा विमर्शः अभवत्। अत्र तस्मिन् सन्दर्भे एव एकः नूतनः प्रकल्पः वर्तते खलु, यत् अत्र केन प्रकारेण भाषा संदर्भित विमर्शो भवेत् इति। आहत्य 21 भाषाणाम् अत्र अन्वितिः वर्तते खलु। तत्र प्रामुख्येन 7 वैदेशिकभाषाः सन्ति। अपि च धन्यवादः। इदानीं यथा अम्बरीश महाभागाः समागताः, तथा अन्येपि संस्कृतभारत्याः प्रान्तप्रमुखमहाभागाः, अन्ये विद्वांसः समागताः। तान् सर्वान् पुनरेकवारं स्वागतीकृत्य, so therefore now the 47th and 48th edition of this, since 2009 we have been doing it, and now it is the 47th and 48th edition of Janhavi International Sanskrit Blind Peer Reviewed e-Journal, which was very shortly, actually Mantri Mahoday actually released this. को सरलता से उपलब्ध कराना, संस्कृत क्षेत्र में हो रहे इनोवेटिव रिसर्च और आइडियाज को टेक्नोलॉजी के माध्यम से स्थापित किया, वैज्ञानिक वैभव को इंटरनेट के माध्यम से विश्वमान सपटल पर लाने हेतु प्रयास करना।
सभी संस्कृत प्रेमी बंधु भगिनियों को मेरा सादर प्रणाम। आज हमने जानवी पत्रिका के 48वें संस्करण का लोकार्पण किया है। उसके लिए मैं सभी को बहुत बहुत बधाई देता हूं। जानवी पत्रिका में देश विदेश के अनेक शोधार्थियों के लेख लिखे जाते हैं और संस्कृत को दुनिया भर में स्थापित करने की दिशा में यह शोध पत्रिका महत्वपूर्ण कार्य कर रही है। और साथ में विश्व संस्कृत सप्ताह पर्व 9 अगस्त से 15 अगस्त तक मनाया जा रहा है। इसकी भी मैं सभी को बहुत बहुत बधाई देता हूं। और हिमाचल प्रदेश सरकार ने संस्कृत को बढ़ावा देने के लिए संस्कृत को राज्य की दूसरी राजभाषा घोषित किया है और उसके साथ साथ संस्कृत को बढ़ावा देने के लिए संस्कृत तीसरी कक्षा से प्रारंभ हम कर रहे हैं। और मैं इस जानवी संस्कृत ई जर्नल के लोकार्पण पर एक बार फिर से सभी को बहुत बहुत बधाई देता हूं। धन्यवाद। महर्षि पाणानि संस्कृत वैदिक विश्वविद्यालय संस्कृत भारती जानवी शोध पत्रिकाणां संयुक्त तत्वावधाने समायोज्यते विश्व प्रतिनिधि भाषासु संस्कृत वैभवम नामे विश्व संस्कृत सप्ताह पर्वाणि आयोजने मुख्य अभ्यागतः श्री गोविंद सिंह ठाकुर, माननीय शिक्षा भाषा कला एवं संस्कृत मंत्री हिमाचल प्रदेश, सारस्वत अतिथि श्री शोभन लाल उकील जी, प्रांत अध्यक्ष अवध प्रांत जहां से कि मैं आता हूं, संस्कृत भारती संरक्षक प्रोफेसर श्री विजय कुमार सीजी, माननीय कुलपति महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालय, समन्वयकः विपिन कुमार झा, संचालकः डॉक्टर सुमन, संयोजिका डॉक्टर सरिता श्रीवास्तव, अन्यान्यपि बंधु बांधव भ्राता भगिनी, शुभ संस्कृत दिवसः अभी कर्तव्यम्। अमृतं संस्कृतं मित्र सरसं सरलं वचः एकतामूलकं राष्ट्रे ज्ञान विज्ञान पोषकम्। जयतु देववाणी संस्कृतं, जयतु भारतवर्षम्। तुम निर्वाह किञ्चित् मह्यं मम मातृभाषा वङ्गभाषा अस्ति। अतः पूर्वं यथा वार्ता जाता आसीत्, वङ्गभाषा संस्कृत भाषायाः द्वयोर्मध्ये किं तत्र वङ्गदेशे प्रदेशे तत्र संस्कृतस्य प्रचार प्रसाराय वङ्गभाषायाः संस्कृतेन सह कीदृशः सम्बन्धः इति विषये किञ्चित् वक्तुम् इच्छामि। सर्वाः भाषा अस्माकं देशस्य ते संस्कृत आधारिताः सन्ति। संस्कृतम् एव तेषां माता। यतः सर्वत्र संस्कृतस्य यत् अस्ति वर्णमाला तदेव अनुसृता भवति। सच्चिदानंद रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। असितगिरि समं स्यात् कज्जलं सिंधु पात्रे सुरतरुवर शाखा लेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानाम् ईशपारं न याति।
बहु बहु धन्यवादः महोदयः। इदानीं कार्यक्रमे अस्मिन् विराजमानः सारस्वत अतिथिमहोदयः श्रीमान् डॉक्टर सुनील के एस महोदयं निवेदयामि यत् अस्माकं मार्गदर्शनं कुर्वन्तु। योऽन्तः प्रविश्य मम वाचम् इमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वक् आदीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। भवति यदनुभावादेडमूकोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनं। श्रीगुरुभ्यो नमः। नमः सदसे सदसस्पतये। मत्कृते केवलं 15 निमेषाः सन्ति, अतः प्रास्ताविकं किञ्चित् कुण्ठनं कृत्वा साक्षात् विषयं प्रति अहं सम्भाषयामि। मत्कृते प्रदत्तविषयस्तावत् कर्णाटभाषा तथा संस्कृतभाषायाः सम्बन्धः कथम् अस्ति इति। अहं तु दाक्षिणात्यः। दक्षिणदेशे विद्यमानाः भाषाः सर्वाः अपि अनितरसाधारणरीत्या संस्कृतभाषया सह सम्बद्धाः सन्ति इति वक्तुं मोमुदे। यतोहि कन्नड भाषा अथवा कर्णाटभाषा कर्णाटभाषासु विद्यमानाः नियमाः, व्याकरणनियमाः ये च सन्ति सर्वेपि नियमाः संस्कृतभूयिष्ठाः एव। मासचतुष्टयात् पूर्वम् अस्माकं राज्ये कर्णाटभाषा श्रेष्ठा वा संस्कृतभाषा श्रेष्ठा वा इति तत्र तत्र संगोष्ठ्यः आयोजिताः। परन्तु पश्यन्तु, संस्कृतभाषायाः वैशिष्ट्यम् एवम् अस्ति। इयञ्च भाषा न केवलं मातृस्थानीया अपि च इतर भाषाणां यादृशरीत्या तत्र इतरभाषाणां परस्परसम्बन्धः समीचीनतया संवर्धयितुं तत्र कारणं भवति। तादृशरीत्या संवर्धिका अपि अस्ति इयञ्च गीर्वाणवाणी। भाषासु व्यावहारिकभाषा, ग्रान्थिकभाषा इत्यादिरूपेण तत्र वैविध्यं वयं पश्यामः। अस्माकं कर्णाटके तावत् संस्कृतभाषा अर्थात् संस्कृतभाषायामेव सम्भाषणं कर्तुं कश्चन ग्रामः एव वर्तते, मत्तूरु इति क्षेत्रम्। मत्तूरु इत्यस्मिन् ग्रामे प्रायशः सर्वेपि कर्णाटकीयाः सर्वेपि संस्कृतभाषायामेव सम्भाषणं कुर्वन्ति। अस्याः भाषायाः वैशिष्ट्यं ते समीचीनतया अवगच्छन्ति, अपि च संस्कृतभाषायाः वैशिष्ट्यं कर्णाटभाषया सह तौलनिक अध्ययनमपि कृत्वा सर्वत्र ते प्रसरणे मग्नाः सन्ति। अत्र तेषाम् अभिप्रायः एवं वर्तते, ये च तत्र ग्रामीणाः सन्ति, अर्थात् ग्रामे निवसन्तः सन्ति, ते सर्वेपि अर्थात् क्षुरिकाः वा अथवा कृषिकः वा अथवा संस्कृतविद्वान् वा
अथवा कर्णाटभाषायां कृतभूरिपरिश्रमाः ये च सन्ति ते सर्वेपि समीचीनतया सरलतया संस्कृतभाषायामेव व्यवहारं कुर्वन्ति। तेषाम् अभिप्रायस्तावत् कर्णाटभाषायां विद्यमाननियमाः संस्कृतभूयिष्ठाः एव, अतः संस्कृतभाषायाः प्रसरणे एवं समसामयिकरूपेण कर्णाटभाषायाम् अपि विद्यमानकाव्यानि यानि सन्ति सर्वेपि संस्कृतमाध्यमेनैव समीचीनतया काव्यानां वैशिष्ट्यम् अस्माकं प्राचीनाः सर्वत्र प्रचारं कुर्वन्तः आसन् इति विचारं सर्वत्र प्रसर्तुं ते मग्नाः सन्ति इदानीं। पश्यन्तु, कर्णाटभाषायां तत्र आहत्य त्रिविधरीत्या कर्णाटभाषायाः प्रवृद्धः अर्थात् प्रवृद्धिः त्रिविधरीत्या समभूत् इति विमर्शकाः कथयन्ति। कर्णाटभाषायां तत्र सर्वप्राचीनरीत्या या कर्णाटभाषा वर्तते, कर्णाटभाषागत व्याकरणनियमाः सर्वेपि संस्कृतभूयिष्ठाः सन्ति, अतः हळेगन्नड इति अस्माकं कर्णाटभाषायां ते कथयन्ति। हळेगन्नड नाम सर्वप्राचीनकन्नडभाषा इति, अर्थात् सार्धैकसहस्रवर्षेभ्यः पूर्वम् अत्रत्य जनाः संस्कृत भूयिष्ठ कर्णाटभाषां ये भाषणम् अर्थात् व्यवहारं ते कुर्वन्तः आसन्, सा भाषा हळेगन्नड अर्थात् सर्वप्राचीन कन्नड इति ते कथयन्ति। तदनन्तरं नडुगन्नड इति, मिडीवल कन्नड इति आंग्लभाषायां वयं कथयामः, अर्थात् माध्यमिकस्तरेण तत्र तत्र संस्कृतभाषा विहाय संस्कृतेतर अर्थात् शुद्ध कर्णाटभाषायामेव तत्र व्यवहारोपयोगी शब्दाः ये च तत्र कर्णाटभाषायां सन्ति तदाधृत्य अनेके कवयः तत्र काव्यानि ते विरचितवन्तः। तदनन्तरम् आधुनिककर्णाटभाषा इति होसगन्नड इति कर्णाटभाषायां वयं कथयामः। आधुनिककर्णाटभाषायां संस्कृतभाषायाः तत्र प्रभावः वर्तते, परन्तु इतरभाषाणां प्रभावः अपि आधुनिककर्णाटभाषायां वयं पश्यामः। अर्थात् तत्र आङ्ग्लभाषायाः प्रभावः, एवमेव ग्राम्यकन्नडभाषायाः प्रभावः अपि वयम् आधुनिककर्णाटभाषायां पश्यामः। यत्किमपि भवतु, तत्र सर्वप्राचीना वा मध्यवर्ती कर्णाटभाषा वा आधुनिककर्णाटभाषा वा, सर्वस्मिन् स्तरेषु संस्कृतभाषायाः प्रभावः कर्णाटभाषायां समीचीनतया वयं पश्यामः। यतोहि कर्णाटभाषायाः कन्नडभाषायाः प्रवृद्धिस्तावत् जैनकविभिः एव तत्र सञ्जाता इति विशिष्टतया अत्र अस्माभिः चिन्तनीयम्। यतोहि कन्नडभाषासु विद्यमानाः ग्रन्थाः सर्वोत्कृष्टग्रन्थाः इति कथयन्ति ये च विद्वांसः। ते सर्वेपि ग्रन्थाः संस्कृतप्रभावेनैव विरचिताः सन्ति। उदाहरणतया रामायणम् आधृत्य अथवा व्याकरणशास्त्रे
हेमचन्द्रस्य काव्यानुशासनमिति अलङ्कारशास्त्रग्रन्थः, एवमेव केशिराजस्य शब्दमणिदर्पणम् इति कर्णाटभाषायां शब्दमणिदर्पणम् इति कश्चन ग्रन्थः वर्तते। शब्दमणिदर्पण नामक ग्रन्थे संस्कृत पाणिनीयव्याकरणनियमाः एव समीचीनतया ते कर्णाटभाषायां किम् आधृत्य नियमान् तत्र उल्लिखति केशिराजः। एवं भाषासम्बद्धग्रन्थेषु सर्वत्रापि संस्कृतभाषायाः प्रभावः समीचीनतया द्रष्टुं वयं शक्नुमः। यथा अस्माकं संस्कृतभाषायां काव्यानुशासनम् अथवा अलङ्कारशास्त्रग्रन्थेषु अथवा अलङ्कारशास्त्रसम्बद्धग्रन्थाः ये च सन्ति सर्वे भागशः अथवा सामान्यतः सर्वेपि ग्रन्थाः कर्णाटभाषायाम् अस्माकं प्राचीन कर्णाटभाषा विद्वांसः कवयः शास्त्रकाराः समीचीनतया ते अनूदितवन्तः। अतः कर्णाटभाषायाः उपरि संस्कृतभाषायाः प्रभावः अनितरसाधारणरीत्या वर्तते इति अस्मिन् विषये तत्र संशीतिलेशः अपि नास्ति। एवमेव तत्र अस्माकं कर्णाटकप्रान्ते बहवः कथयन्ति संस्कृतभाषा तावत् मनुवादिनां कृते विद्यमाना भाषा इति, अथवा ब्राह्मणानां कृते एव विद्यमाना भाषा इयञ्च संस्कृतभाषा इति। परन्तु ते न जानन्ति यां च कन्नडभाषां ते सम्भाषयन्ति, कन्नडभाषासु व्यावहारिककन्नडभाषासु अपि समीचीनतया संस्कृतभूयिष्ठशब्दाः एव ते प्रयुज्यमानाः सन्ति इति अज्ञाततया ते संस्कृतभाषाम् आदरन्ति। अत्र विशिष्य घटनाम् एकां संस्मारयामि। पश्यन्तु, षोडशे शतके कन्नडसाहित्ये कश्चन कविः समागतः, तस्य नाम आण्डय्य इति। स तु संस्कृतभाषां समीचीनतया अध्ययनं कृतवान्, परन्तु तस्य अभिप्रायः एवम् आसीत्, किमर्थं संस्कृतभाषा आधृत्य काव्यादिनिर्माणं कार्यम्, संस्कृतभाषां विहाय केवलं प्रान्तीयभाषाम् आधृत्य एव, अर्थात् कन्नडभाषायामेव अहं काव्यमेकं विरचयामि इति भावनया सः ग्रन्थम् एकं व्यरचि। तस्य ग्रन्थस्य नाम अहं न स्मारयामि। बहु समीचीनतया सः ग्रन्थं लिखितवान्। संस्कृतभाषां विना केवलं कर्णाटभाषायामेव ग्रन्थं रचयामि इति भावनया सः ग्रन्थं व्यरचि। परन्तु ग्रन्थस्य अन्ते स एव कथयति, अज्ञाततया मया तु महान् प्रयासः कृतः, संस्कृतं विहाय कन्नडभाषायामेव अहं ग्रन्थं रचयामि इति सङ्कल्पं कृत्वा अहं ग्रन्थम् आरब्धवान्, परन्तु इदानीम् अज्ञाततया संस्कृतभूयिष्ठ अलङ्काराः, संस्कृतभाषायां विद्यमान छन्दांसि, संस्कृतव्याकरणनियमाः ये च सन्ति सर्वेपि मम काव्ये अज्ञाततया समीचीनतया सर्वमपि प्रयुक्तम्। अतः मया अवगतं, संस्कृतं विहाय कदापि प्रान्तीयभाषायाम् एव ग्रन्थरचनादिकं कर्तुम् अशक्यम् इति। अतः ग्रन्थस्य अन्ते सः प्रामाणिकतया कार्तज्ञं समर्पयति संस्कृतभाषां तथा संस्कृतभाषायां ये च कवयः शास्त्रकाराः सन्ति तेषां कृते। यतोहि मङ्गलपद्ये एव समीचीनतया सः
इन्द्रवज्रावृत्तं सः तम् आधृत्यैव श्लोकमेकं रचयति। इत्थं भूते पश्यन्तु, दक्षिणदेशे याः भाषाः सन्ति, भवतु कन्नडभाषा वा तमिळुभाषा वा तेलुगुभाषा, आहोस्वित् कोङ्कणी अथवा तुळु, एवं रीत्या याः भाषाः अस्माकं दक्षिणदेशे वयं पश्यामः, सर्वाः अपि भाषाः समीचीनतया संस्कृतम् आधृत्यैव सन्ति। अपि च कर्णाटकभाषायां शासनादिकं यदि वयं पश्यामः, यतोहि शिलाशासनं वर्तते, शिलाशासनानि वर्तन्ते, एवमेव ताम्रशासनानि वर्तन्ते। एते सर्वेपि संस्कृतमाध्यमेनैव अस्माकं प्रान्तीय बहवः क्षेत्राधिपाः संस्कृतम् आधृत्य एव ते रचितवन्तः। अतः संस्कृतभाषां विहाय यां काम् अपि भाषां समीचीनतया अर्थात् भाषाशास्त्रज्ञाः समीचीनतया ते कथयन्ति। संस्कृतं विना यदि एका भाषा वर्तते चेत् अन्यून अनतिरिक्ततया नियमरूपेण वा अथवा यथा कथञ्चित् संस्कृतभाषायाः प्रभावम् आधृत्यैव ते ग्रन्थान् रचयन्ति, न अन्यथा इति। अतः संस्कृतभाषायाः प्रभावः कन्नडभाषासु, न केवलं कन्नडभाषायाम् अपि च दक्षिणभारते विद्यमान सर्वाः अपि भाषाः समीचीनतया संस्कृतभाषायाः प्रभावे एव अन्तर्भूताः सन्ति इत्युक्त्वा अहं विरमामि। अवकाशं प्रदत्तवद्भ्यः मन्मित्रेभ्यः डॉक्टर बिपिन कुमार झा वर्येभ्यः पुनरेकवारं कार्तज्ञं समर्प्य, इयञ्च जाह्नवी समीचीनतया प्रवहन्ती वर्तते। एवमेव प्रवहमाना अस्यां जाह्नव्यां वयं सर्वेपि किं काकस्नानरीत्यैव अत्र निमज्य कृतज्ञताभावम् अनुभवेम इत्युक्त्वा विरम्यते मया। धन्यवादाः। महोदयाय धन्यवादः। इदानीम् अहं श्रीमान् रूबलपाल महोदयं निवेदयामि यत् 10 निमेषस्य कृते अस्मान् बोधयतु। हरि ओम्। श्रूयते श्रूयते वा? श्रूयते। अस्तु, समीचीनं। सर्वेभ्यो नमो नमः। शरीरं स्वरूपं। हरि ओम्। चलच्चित्रं नास्ति। अहं तु जङ्गमदूरवाणी द्वारा करोमि, तदर्थम् असौविध्यं भवति तत्र वीडियो माध्यमेन। समस्या नास्ति। अस्तु अस्तु, समीचीनं। तर्हि अहम् आरम्भं करोमि। अस्तु। शरीरं स्वरूपं सदा रोगमुक्तं, यशश्चारुचित्रं धनं मेरुतुल्यं, गुरोरङ्घ्रिपद्मे मनश्चिन्नलग्नं, ततः किं ततः किं ततः किं ततः किम् इति गुरु मदीयान् सर्वान् गुरुदेवान् नमस्कृत्य अहम् अद्यस्मिन् संस्कृतसप्ताहपर्वणि आयोजितायाम् आलोचनायां सत्रे अहं मम विषयम् उपस्थापयामि। मदीय विषयः खलु
बंगभाषायां तथा बंगभाषायाः गद्यसाहित्यस्य यः खलु जनकः पंडितः ईश्वरचंद्र विद्यासागरः तस्य कृतौ तथा तस्य साहित्ये संस्कृतभाषायाः वैभवम् अस्माभिः ज्ञायते यत् यथा विश्वप्रतिनिधिषु भाषासु सर्वासु एव संस्कृतस्य वैभवम् अतीव सुस्पष्टं नाम एतद्विषये पूर्वस्मिन् दिवसे तथा मम पूर्ववक्तृभिः सुन्दरतया उपन्यस्तं कन्नडभाषायां संस्कृतभाषायाः वैभवं तथा संस्कृतभाषायाः प्रभावः तथैव बंगभाषायामपि संस्कृतभाषायाः प्रभावः तथा साक्षात्तया संस्कृतभाषायाः वैभवं सुस्पष्टमस्ति। तत्तु व्याकरणशास्त्रचर्चायां तथा दर्शनचर्चायां साहित्यचर्चायां सर्वत्र एव। अत्राहं विशेषतया ईश्वरचंद्र विद्यासागरस्य गद्यसाहित्ये संस्कृतस्य वैभवं कीदृशं नाम संस्कृतभाषया सह पंडित ईश्वरचंद्र विद्यासागरस्य बंगभाषायाः कीदृशसम्बन्धः तदेव अत्र सामान्यतया उपन्यासं कर्तुम् अहं यत्नं करिष्यामि। प्राथम्येन तत्र ईश्वरचंद्र विद्यासागरः 1820 इति ख्रीष्टाब्दे नाम ऊनविंशशताब्द्यां वंगदेशे आविर्बभूव। तस्मिन् समये तु वंगदेशे बंगगद्यसाहित्यस्य सुचारुतया निर्माणं केवलं राममोहन रायेन किंचित् कृतं परन्तु तादृशं न जातम्। तर्हि विद्यासागरः आसीत् संस्कृतपण्डितः सकलु संस्कृतमहाविद्यालये सम्यक्तया न्यायशास्त्रस्य दर्शनशास्त्रस्य व्याकरणशास्त्रस्य पाठं नीतं। तदर्थं तेन अवगतं यदि सुचारुतया तत्र शैल्पिकरूपेण यदि संस्कृत वंगसाहित्यस्य चर्चा तथा वंगसाहित्यस्य निर्माणं कर्तुम् आवश्यकमस्ति तर्हि तत्र संस्कृतभाषायाः चर्चा अत्यावश्यकी। तदर्थमेव तेन किं कृतं रामायणम् आश्रित्य शिकारवनवास तथा उत्तररामचरित आश्रितं शिकारवनवास इति ग्रन्थः विरचितः तथा अनुवादसाहित्यरूपेण वेतालपञ्चविंशति इति ग्रन्थः विरचितः विद्यासागरेण। अपि च महाकवेः कालिदासस्य अभिज्ञानशकुन्तलम् इति नाटकमाश्रित्य शकुन्तला इति प्रबन्धः विरचितः। यदि एतेषु वङ्गीयसाहित्येषु नाम विद्यासागर विरचितेषु साहित्येषु सम्यक्तया अस्माभिः अवधानं क्रियते तथा शोधपत्रनिर्माणस्य कृते यदि अस्माभिः ध्यानं प्रदीयते तत्र अवश्यमेव संस्कृतभाषया साक्षात् प्रभावः दृश्यते। शब्दगतदृष्ट्या विषयगतदृष्ट्या तथा रीत्यामपि संस्कृतस्य प्रभावः सुस्पष्टमस्ति। ईश्वरचंद्र विद्यासागरस्य सर्वोत्कृष्टः कृतिः खलु संस्कृतव्याकरण कौमुदी नाम अस्माभिः ज्ञायते महावैयाकरणेन भट्टजीदीक्षितेन व्याकरण सिद्धांत कौमुदी वैयाकरण सिद्धांत कौमुदी इति ग्रन्थः विरचितः। तर्हि बंगभाषायां यथा संस्कृत व्याकरण शिक्षा सम्यक्तया भवेत् तदर्थं तेन बंगभाषायां सर्वप्रथममेव ईश्वरचंद्र विद्यासागरेण व्याकरण कौमुदी इति ग्रन्थः विरचितः। न केवलम् एतत् तेन संस्कृत व्याकरणम् उपक्रमणिका इति ग्रन्थः संस्कृत भाषा विषयक प्रस्ताव इत्यादयः ग्रन्थाः विद्यासागरेण विरचिताः। अस्माभिः इदानीं व्याकरण कौमुदी ईश्वरचंद्र विद्यासागरस्य व्याकरण कौमुदी इति ग्रन्थं प्रति एकवारं ध्यानं यदि दीयते तर्हि तत्र किं दृश्यते नाम भट्टजीदीक्षितेन किं कृतं
तथा पाणिनिना महेश्वरात् तु अयून् इत्यादि 14 माहेश्वरसूत्रम् अवगतम्। तदनन्तरं सिद्धान्तकौमुद्याम् एतेषां 14 माहेश्वरसूत्राणां सम्यक्तया व्याख्या दृश्यते व्यक्तिनिर्माणद्वारा। परन्तु यथा बंगदेशे व्याकरणचर्चा, संस्कृतव्याकरणचर्चा सारल्येन भवितुम् अर्हति, तदर्थं विद्यासागरेण केवलं स्वरवर्ण व्यञ्जनवर्ण तथा अ आ इ उ एवं प्रकारेण वर्णानां सारल्येन तेन उपन्यासं कृतम्। न केवलम् एतत्, तेन वर्णपरिचयः नाम एक सर्वोत्कृष्ट ग्रन्थः विरचितः, यत्तु अस्माकं वङ्गदेशे वङ्गीयानां कृते प्राथमिकग्रन्थः वर्णपरिचय। अस्य ग्रन्थस्य धारणा तथा अस्य ग्रन्थस्य प्रेरणा तु पाणिनि तथा संस्कृत वैयाकरणानां सकाशात् विद्यासागरेण प्राप्ता। तथा च वैयाकरण सिद्धांत कौमुदी इति ग्रन्थस्य यथा भाग विभाग वर्तते, पूर्वार्धम् उत्तरार्धम्, तथैव विद्यासागरेण प्रथम भाग, द्वितीय भाग, तृतीय भाग, चतुर्थ भाग एवं प्रकारेण ग्रन्थस्य विभागः कृतः। सन्धि विषये सिद्धांत कौमुदीकारेण किं कृतं? स्वरसन्धि, व्यञ्जनसन्धि, विसर्गसन्धि, परन्तु विद्यासागरेण केवलं सन्धिद्वयं स्वीकृतं, स्वरसन्धि, व्यञ्जनसन्धि। तत्र सम्यक्तया उपन्यासनं अस्ति। तथा व्याकरण सिद्धांत कौमुद्यां प्रकरणानुसारं संज्ञा प्रकरणं, परिभाषा प्रकरणम् इत्यादि रूपेण पाणिनि सूत्राणां व्याख्यानम् अस्ति। परन्तु विद्यासागरेण एवं न कृतं, केवलं प्रत्ययस्य संज्ञा, प्रत्यय, धातु इत्यादीनां संज्ञा साक्षात्तया उक्तम्। विद्यासागरेण प्रातिपदिक, यथा पाणिनिना सूत्रं कृतम् अर्थवत् अधातुरप्रत्ययः प्रातिपदिकं, कृत्तब्ज समासश्च धातुविषये भुवाद धातवः, समभ्यन्त धातवः, परन्तु विद्यासागरेण एवं न कृतं। तेन उक्तं किं? न क्रियावाचक, वस्तुवाचक तथा विशेषणवाचक शब्दानां बोध येन जायते तदेव प्रातिपदिकम्। एवं प्रकारेण प्रकृति प्रातिपदिक सारल्येन प्रातिपदिकस्य नाम शब्दस्य प्रकृतेः धातोः उपन्यासनं विद्यासागरेण कृतम्। तर्हि एवं तत्र व्याकरणकौमुदी ग्रन्थे संस्कृतव्याकरणस्य सारल्येन आलोचना वर्तते। तर्हि अत्र सम्बन्धः किं? विद्यासागरेण किं कृतं? विद्यासागरेण संस्कृतस्य पाठदानं कृतं। न केवलम् एतत्, यदि परवर्तिनि वङ्गीयव्याकरणे अस्माभिः ध्यानं दीयते तर्हि तत्रापि तस्यैव संस्कृतव्याकरणस्य प्रभावः अस्ति। यथा अस्माकं वङ्गदेशे सत्त्वविधान, नत्वविधान एवं प्रकारेण तत्र वङ्गीयव्याकरणशिक्षा भवति, यस्य तु प्रेरणा व्याकरणकौमुदी ग्रन्थे यथा अस्ति तथैव अस्माकं वङ्गीयव्याकरणेषु अपि तादृशी एव धारणा तथा तादृशी एव रीति प्रचलिता अस्ति। न केवलम् एतत्, किं न एतत् व्याकरणकौमुदी विषये मया आलोचना प्रस्तुता। विद्यासागरस्य गद्यसाहित्ये यदि गद्यसाहित्यस्य रीति अस्माभिः पर्यालोच्यते तर्हि तस्यां रीत्यामपि संस्कृतशब्दानां भूरिशः प्रभावः अस्ति, भूरिशः वैभवम् अस्ति। यथा श्रीचरणेषु, मदीय ग्रन्थ इत्यादि तत्समशब्दानां नाम संस्कृतशब्दानां साक्षात्तया उल्लेखः तत्र दृश्यते। नाम संस्कृत शब्द बहुलमासीत् विद्यासागरस्य गद्यसाहित्यं, गद्यसाहित्य रीति। तर्हि संस्कृत शब्दभाण्डारस्य प्रभावः विद्यासागरस्य गद्यसाहित्ये एवं प्रकारेण दृश्यते। तत्तु शोधकार्ये यदि अस्माभिः शोधपत्रं निर्मातुम् इष्यते तर्हि तत्र अवश्यमेव एतद्विषये आलोचना कर्तुं शक्यते। न विद्यासागरः यदा पत्रं लिखति तर्हि पत्रस्य अन्तिमे तेन प्रारम्भे श्री श्री हरिशरणम् इत्यादि शब्दानां साक्षात्तया
उल्लेखः विद्यासागरेण कृतः एव। एवं प्रकारेण विद्यासागरस्य कृतौ सर्वत्र एव संस्कृतस्य प्रभावः अतीव सुस्पष्टमस्ति। संस्कृतस्य वैभवं विद्यासागरस्य कृतौ अतीव सुस्पष्टमस्ति। तत्तु पर्यालोचना तथा शोधकार्यस्य विषयः अस्ति। न विद्यासागरेण तस्यां गद्यरीत्यां तस्य गद्यरीत्यां या रीति बंगभाषया या रीति प्रस्तुता सा रीति खलु साधुभाषा इति। तर्हि साधुभाषा अस्माकं बङ्गदेशे अनन्तरं बङ्गभाषा विवर्तनं जातं चलितभाषा। तर्हि साधुभाषा विद्यासागरस्य साधुभाषायां यदि ध्यानं दीयते तत्र संस्कृतस्य साक्षात् प्रभावः अस्ति। एवं प्रकारेण मया विशेषतया बङ्गभाषाकारः ईश्वरचन्द्र विद्यासागरः तथा संस्कृतभाषा इति प्रबन्धे विद्यासागरस्य साहित्ये विद्यासागरस्य कीतो विद्यासागरस्य रचनायां तथा सर्वत्र संस्कृतस्य कीदृशः प्रभावः कीदृशं वैभवम् अस्ति तत् विषये सामान्यतः आलोचना प्रस्तुता। सर्वेभ्यः पुनः नमो नमः। बहु बहु धन्यवाद महोदयः। इदानीम् अहं डॉक्टर रामेश्वर तिवारी महोदयं निवेदयामि यत् ते स्ववचोभिः अस्मान् बोधयतु। अस्माकं पार्श्वे समयः न्यूनः एव अस्ति, एतदर्थं मम ध्वनिः गच्छति? श्रूयते महोदय। आगच्छति। अल्पकाले एव स्ववक्तव्यं पूर्णं करोमि। वादी मूकतिरङ्कति क्षतिपतिर्वैश्वानरः सीतति क्रोधी शाम्यति दुर्जनः सुजनति क्षिप्रानुगः खञ्जति गर्वी खरवति सर्वविच्च जडति त्वन्यन्त्रणा यन्त्रितः श्रीर्नित्ये बगलामुखी प्रतिदिनं कल्याणि तुभ्यं नमः कल्याणि तुभ्यं नमः। अयि संस्कृत सेवाव्रतिनः विश्व संस्कृत सप्ताह पर्वणि अन्ताराष्ट्रिया सप्तदिवसात्मिका विचारगोष्ठ्यां विश्व प्रतिनिधि भाषासु संस्कृत वैभवम् इति शीर्षकाधृत्य द्वितीय दिवसे अद्य अस्माकं मध्ये मुख्याभ्यागत रूपे विराजमानाः अखिल भारतीय महामंत्री संस्कृत भारत्याः अस्माकं संरक्षकाः श्रीमन्तः श्रीशः देव पुजारी महोदयाः, सारस्वतातिथिरूपेण उपस्थिताः जैन महाविद्यालयस्य संस्कृत विभागाध्यक्षाः बेंगलुरुनगरतः संस्कृत सेवाव्रतिनः डॉक्टर सुनील के.एस. महोदयाः, आमंत्रित विद्वांसः श्री रुबलपाल महोदयाः, संरक्षकाः डॉक्टर विजय कुमार सी.जी. महोदयाः, समन्वयकाः शिक्षण प्रमुखाः संस्कृत भारती महेंद्रगढ़ हरियाणा प्रदेशस्य तथा च जाह्नवी संस्कृत ई-जर्नल इत्यस्य संस्थापकाः, संपादकाश्च अस्माकं मित्रमणयः डॉक्टर विपिन कुमार झा महाशयाः, संयोजकाः डॉक्टर सरिता श्रीवास्तवः, डॉक्टर मदन मोहन तिवारी, डॉक्टर रवि कुमार शास्त्री महोदयाः, संचालिका सुश्री रजनी सैनी भगिनी। मम वक्तव्य शीर्षकः अस्ति भोजपुरी भाषायां संस्कृत भाषायाः प्रभावः। भोजपुरी भाषा रसात्मिका भाषा अस्ति। वदनेनैव रसस्य प्रवाहः जायते। यद्यहं भोजपुरी भाषां वदामि तर्हि सर्वे शब्दाः संस्कृतनिष्ठिकाः शब्दाः केवलं संस्कृततः अपभ्रंशं भूत्वा भोजपुरी मध्ये आगताः सर्वे शब्दाः। पश्यतु केन रूपेण भोजपुरी मध्ये संस्कृतस्य शब्दाः अपभ्रंशं भूत्वा आगताः। अपभ्रंशम् एकवारं विवेचयामि। अपभ्रंशं वा अपभ्रष्टः कः भवति? अपभ्रंश रूपे पतंजलि महाभाष्ये सर्वप्रथमम् एव उच्यते यत् यो हि शब्दान् जानाति अपशब्दान् अप्यसौ जानाति अल्पीयांसः शब्दाः भूयांसः अपशब्दाः एकैकस्य हि शब्दस्य बहवः अपभ्रंशाः तद्यथा गावी गोड़ी गोतोलिका गोपोतिका इत्यादयः। अपभ्रंशः अपशब्दः भवति। ते अपशब्दः इत्यस्य अर्थः अत्र कुशब्दः नास्ति, कुत्सितः शब्दः नास्ति। कुत्सित शब्दस्य पर्यायः कुत्सितः शब्दः कुशब्दः, किन्तु ये शब्दाः अपभ्रष्टः अपभ्रंशः भूत्वा अस्माकं मध्ये आगताः ते अपभ्रंश शब्दाः। अपभ्रंश शब्देनैव संस्कृतेतर विश्वस्मिन्
याः भाषाः सन्ति ताः सर्वाः भाषाः व्यावहारिकी भाषारूप मध्ये विराजमानाः सन्ति। तासु भाषासु मध्ये एव एका भाषा भोजपुरी भाषा अस्ति। तस्यां भोजपुरी भाषायां पतंजलि महाभाष्यस्य एकं प्रमाणमहं ददामि यत् अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः। अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः अनेन वाक्येन स्पष्टं भवति यत् अपशब्दस्यापि यदि ज्ञानं भवति यत् अयं शब्दः अपशब्दः तर्हि तस्य शब्दज्ञानेपि धर्मः भवति इति पतंजलिः वदति। तत्र उदाहरणमपि अस्ति यर्वाणस्तर्वाणो नाम ऋषयो बभूवुः इत्यादयः। तस्मिन् मध्ये अहं न गच्छामि, अल्पः कालः। भोजपुरी मध्ये संस्कृतस्य प्रभावः पश्यतु। एकः शब्दः अस्माकं मध्ये भोजपुरी भाषायाम् अस्ति बाटी इति, बाटी चोखा। बाटी इत्यस्य शब्दस्य संस्कृतं भ्राष्टि भवति, भ्राष्टि। अम्बरीशं रणे भ्राष्टे तथा चैव नृपात्मजे अपरकोशे उच्यते। तर्हि भ्रष्टनस्य, भञ्जनस्य, भुञ्जनस्य इत्यस्याः क्रियायाः यः शब्दः भवति तः सा भ्राष्टि इति। भ्राष्टि इत्यनेन विकृतो भूत्वा बाटी भवति। चोखा एकः शब्दः, बाटी चोखा खादामि। चोखा अस्य शब्दस्य चक् तृप्तौ धातुना निर्माणो भवति। चक् तृप्तौ धातुपाठे चक् तृप्तौ इत्यस्य पाठः अस्ति, तेन चोखा शब्दस्य निर्माणः भवति। भोजपुरी भाषायाम् एह्वात्, एह्वात् आयुष्मतीनां कृते अस्ति। आयुष्मती इत्यस्य शब्दस्य विकृतिर्भूत्वा एह्वात् शब्दस्य प्रयोगो भवति। ऐचल्, ऐचल् इति शब्दस्य प्रयोगो भवति भोजपुरी भाषायाम्। ऐचल् इति अतिचञ्चलः, अतिचञ्चल शब्देन ऐचल् इत्यस्य प्रयोगो भोजपुरी भाषायां भवति। तुरत् एकः शब्दः अस्ति, तुरत्, त्वरित करोति। त्वरित इत्यस्य अपभ्रंशः त्वरित अस्ति। पिया एकः शब्दः अस्ति, पिया। पिया प्रिय इत्यस्य शब्दस्य अपभ्रंशः अस्ति। ऐसन्, ऐसन् जैसन्। अतिशायिनः एकः शब्दः संस्कृतस्य अस्ति। अतिशायिन शब्देन ऐसन् अस्य शब्दस्य निर्माणोपभ्रंशो भूत्वा भवति। मित्रः एकः शब्दः अस्ति। मित्र शब्देन अपभ्रंशो भूत्वा मीत इति शब्दो भवति भोजपुरी भाषायां। मित्र शब्दस्य व्याख्या भवति मा शब्दे माने च धातुना, मा शब्दे धातु माने धातुना। मामयति जानाति सर्वं यः सः मित्रम्। अत्र डित्र प्रत्ययो भवति, अजः लिंग शब्दः भवति अयम्। और एकः शब्दः अस्ति, और। और इत्यस्य अवरः शब्दः संस्कृतः, संस्कृतम् अस्य अवरः, अवरः इत्यनेन अपभ्रंशो भूत्वा और भवति। एकः शब्दः भवति परोजनः। प्रयोजनः अस्य संस्कृतं भवति, प्रयोजनः। प्रयोजनः इत्यस्य विकृतिर्भूत्वा परोजनं, परोजन भवति। खेती क्षेत्रीय भाषया आगच्छति। सांझापराति एकः परिनिष्ठितः शब्दः भोजपुरी भाषायां भवति। विवाहकाले, सायंकाले, प्रातःकाले च महिलानां गानं भवति, एकं गीतं भवति, विशिष्टं गीतं भोजपुरी भाषा क्षेत्रे। सायं प्रतीकम् एकः शब्दः अस्ति भोजपुरी भाषायां, सायं प्रतीकम्। सायं प्रतीकं शब्देन संझापराति इत्यस्य विकृतिर्भवति। भोंकना, कुत्ता भोंकता है, भोंकना इत्यस्य बुक् भाषण इति धातुना भोंकना भवति। भुच्चड शब्दः अस्ति, भुच्चड। अस्य संस्कृतं भवति भूचडः। स्थिरमतिः यः भवति सः भुच्चडः। यस्य मति स्थिरमतिः भवति सः भुच्चडः। चिरकुट एकः शब्दः भवति, चिरकुट, चिरकर्पटः। चिरकर्पट शब्देन चिरकुट शब्दस्य निर्मितिर्भवति। चोट्टा एकः शब्दः अस्ति, चौरकर्मे प्रयुक्तः चोरट। चोरट शब्देन चोट्टा भवति। चौखट एकः शब्दः भवति यस्मिन् कपाटिका सन्नद्धा जाता, चौखट। चतुष्काष्ठः अस्य संस्कृतं, संस्कृतेन अपभ्रंशः भूत्वा चतुष्काष्ठः। चौकन्ना एकः शब्दः अस्ति, चतुष्कर्णः अस्य संस्कृतं भवति।
सस्ता एकः शब्दः अस्ति, समर्घता अस्य संस्कृतं भवति। तथा च जेमे केमे ऊमे त्रयः शब्दाः, जेमे केमे ऊमे त्रयः शब्दाः। अस्य संस्कृते संस्कृतमस्ति यस्मिन् कस्मिन् तस्मिन्, यस्मिन् जेमे कस्मिन् केमे तस्मिन् ओमे, जिसमें किसमें उसमें हिन्द्यां प्रयोगो भवति। तथा च भोजपुरी भाषायां जेमे केमे ओमे अपभ्रंशः भूत्वा संस्कृतस्य भोजपुरी भाषायाम् इमे शब्दाः आगच्छन्ति। बीरवाई एकः शब्दः अस्ति, बीजवपाई अस्य हिंदी भाषा, तथा च बीजवपनं संस्कृतभाषा अस्य अस्ति। अनेन प्रकारेण बहवः शब्दाः भोजपुरी भाषायां प्रयुक्ताः भवन्ति। एते शब्दाः संस्कृत भाषातः परिनिष्ठितं भूत्वा अपभ्रंशरूपेण भोजपुरी भाषायां प्रयोगो भवति। अनेन प्रकारेण वयं सर्वे जानीमः यत् भोजपुरी भाषा संपूर्णरूपेण संस्कृत नैष्ठिकी भाषा एव अस्ति। केवलम् अपभ्रंश कार्यम् एव अत्र दृश्यते। अपभ्रंश रूपेण काव्यमीमांसायां राजशेखरकारेण उच्यते, शब्दार्थौ ते शरीरं संस्कृतमुखं प्राकृतं बाहुः जघनम् अपभ्रंशः पैशाचं पादौ उरोमित्रम्। अनेन प्रकारेण भोजपुरी भाषायां संस्कृतस्य प्रभावः केन प्रकारेण अस्ति, एतत् सर्वम् अल्पकाले एव विवेचयित्वा अहं सर्वान् धन्यवादं वितीर्य विरमामि, प्रणमामि च। बहु बहु धन्यवाद महोदयः। कार्यक्रमस्य सत्रे मुख्य अभ्यागतेभ्यः मुख्य अतिथि श्रीमान् श्रीशदेव पुजारी महोदयं निवेदयामि यत् ते स्ववचोभिः अस्मान् बोधयन्तु। नमः सर्वेभ्यः। कार्यक्रमस्य समयः अतीतः। अत्र आहूय विदुषां भाषणानि श्रुत्वा अहमपि लाभान्वितः जातः। अतः अद्य कार्यक्रमस्य समाप्तिः भवेत् इति निवेद्य विरमामि। धन्यवादः। महोदयः, भवताम् आशीर्वादं विना अस्मान् कथं गति भविष्यति इति धिया भवत्कृते कालाधीनाः वयम् इत्यत्रापि सामञ्जस्यं वर्तते एव। अतः विनिवेद्यन्ते यत् भवन्तः आशीर्वदन्तु इति कृपया। कियान् कालः अवशिष्टः? 15 निमेषान् अत्र भवन्ति अस्माकं कृते। आशीर्वादः तु भवतु एव महोदयः। रामकेश्वरवोऽहं प्रणमामि। नमस्ते। मराठी भाषा विषये मया वक्तव्यम् इति सूचना अस्ति। कारणं मम मातृभाषा अपि मराठी अस्ति। मराठी भाषा बहु प्राचीना इति किन्तु प्राचीनः ग्रन्थः अस्ति ज्ञानेश्वरी इति। ज्ञानेश्वरः इति कश्चन सन्तः तेन भगवद्गीतायाः उपरि टीकाग्रन्थः रचितः। तस्य नाम अस्ति ज्ञानेश्वरी। प्रचारः अस्ति ये संस्कृतं न जानन्ति स्म तेषाम् अवगमनाय मराठी भाषायां प्राकृतभाषायां गीतायाः उपरि टीकाग्रन्थः ज्ञानेश्वरेण रचितः। किन्तु यदा अहम् 18 अध्यायम् उद्घाटितवान्, पठनस्य आरम्भं कृतवान्, तदा तत्र ओवी इति छन्दः अस्ति। 10 ओवीनां पठनानन्तरं मया अनुभूतं तत्र एकोऽपि मराठी शब्दः नास्ति। सर्वे शब्दाः संस्कृतशब्दाः। प्रचारः अस्ति मराठी भाषायां टीकाग्रन्थः रचितः इति। कारणं सर्वे संस्कृतं न अवगच्छन्ति। मध्यकाले
आसन् तर्हि तु संस्कृतप्रकरणं काव्यमेव लिखितं। यथा पंचमी कक्षायाम् अहं पठन् आसम् तदा लोकाख्यानम् इति आसीत्। तत्र एका पङ्क्तिः अस्ति, पाकी उपानः तदे शिक्षकः पाठसार्थं न वेदितवान्। अहमपि न ज्ञातवान्। महोदय क्षम्यतां, वीडियो कृपया ऑफ करोतु, यतोहि ध्वनिः मध्ये मध्ये कर्तनं भवति। वीडियो ऑफ करोतु तर्हि सम्यक् आगच्छति। प्रायः नेटवर्क् समस्या अस्ति, केवलं ध्वनिः एव भवेत्, वीडियो कारणात् कर्तनं भवति मध्ये मध्ये। श्रूयते श्रूयते किम्? आम् आं महोदय, सम्यक् रूपेण। आम् आम्। आधुनिकाः अपि संस्कृतस्य आधारेण एव काव्यं रचितवन्तः सन्ति। यथा उदाहरणं रूपेण विनायक दामोदर सावरकरः अर्वाचीनः कविः, तेन बहूनि काव्यानि रचितानि। तत्र एकं काव्यम् अतिप्रसिद्धं जातं, कारणं मंगेशकर परिवारेण तस्य गायनं कृतम्। अतः संपूर्णे महाराष्ट्रे सर्वेषां मुख्य महोदय कृपया अनम्यूट करोतु, म्यूट जातम्। यशोयुतां वन्दे इति पंक्तिद्वयं संस्कृतेनैव अस्ति। यः संस्कृतं न जानाति सः काव्यं पाठयितुं न शक्नोति। यद्यपि सः एमए बीएड इत्यादि उपाधिं प्राप्तवान् अस्ति, तथापि मराठी काव्यं पाठयितुं तस्य क्षमता न भवति। इदानीं नूतनतया शब्दानां रचना अपि मराठी भाषायां भवति। यथा अपार्टमेंट निमित्तं सह निवासः, फ्लैट निमित्तं सदनिका इत्यादयः शब्दाः साम्प्रतं वार्तापत्रिकासु प्रचलिताः सन्ति। मराठी शब्दाः इति मत्वा ते प्रयोगं कुर्वन्ति, किन्तु संस्कृतस्य आधारेण एव एते शब्दाः निर्मिताः। अन्यथा शब्दरचना कठिना। अतः प्राचीनकालतः आरभ्य अर्वाचीनकालपर्यन्तं सर्वैः संस्कृतस्यैव प्रयोगः काव्ये कृतः अस्ति। हिंदी भाषायां लिंगद्वयम् अस्ति, संस्कृते लिंगत्रयम् अस्ति, मराठी भाषायाम् अपि लिंगत्रयम् अस्ति। पुनः संस्कृत भाषायां साहित्ये ये छन्दाः प्रयुक्ताः ते सर्वे छन्दाः अपि मराठी भाषायाम् अपि प्रयुक्ताः सन्ति। अतः संस्कृत भाषा संपूर्णतया प्रभावी अस्ति, मराठी भाषायाः उपरि प्रभावं जनयति। यदि संस्कृतम् अपसारयामः चेत् मराठी कुत्रापि न तिष्ठति। अतः मराठी भाषायाः लिपिः अपि समाना वर्तते। अतः पठने अपि काठिन्यं नास्ति। बहवः तादृशाः अंशाः सन्ति येषां विषये निरूपणं शक्यते, किन्तु समयस्य मर्यादा अस्ति। अतः अहं विरमामि। संस्कृतं।
धन्यवाद महोदय, बहु बहु धन्यवादः। इदानीम् अहं धन्यवादज्ञापनार्थं डॉक्टर विपिन कुमार झा महोदयं निवेदयामि। धन्यवाद रजनी। नमः सभाभ्यः सभापतिभ्यश्च नमो। अद्यतनीयाः औपचारिकदृशा मुख्यागताः भवन्ति श्रीमन्तः श्रीसदेव पुजारी महाभागाः। इमे तु अस्मत् अभिभावकाः सन्ति, अस्मत् प्रेरकाः भवन्ति। इमे संक्षेपेणेव मराठी काव्य पठन पाठने संस्कृतस्य अपरिहार्यत्वं दर्शितवन्तः। अतः एतेभ्यो महानुभावेभ्यो संस्कृत भारती महेंद्रगढ़ पक्षतः, महर्षि पाणिनि वैदिक विश्वविद्यालय पक्षतः, जाह्नवी शोध पत्रिका पक्षतः, अस्मत् पक्षतश्च सादरं सश्रद्धं सभक्तिकं कार्तज्ञं विभर्मि। एवमेव अत्र सारस्वतातिथिरूपे वर्तन्ते डॉक्टर सुनील केएस महाभागाः। एते महानुभावाः हरे कर्णाट भाषा, नडुक कर्णाट भाषा, आधुनिक कर्णाट भाषा तथा संस्कृत भाषा एतेषां सर्वेषां सर्वासां भाषाणां उदाहरण पुरस्सरं सम्यक् रूपेण विवरणं दत्तवन्तः उपस्थापितवद्भ्यः सुनील केएस महोदयेभ्यः संस्कृत भारती महेंद्रगढ़ पक्षतः, महर्षि पाणिनि वैदिक विश्वविद्यालय पक्षतः, जाह्नवी शोध पत्रिका पक्षतः, अस्मत् पक्षतश्च धन्यवादान् विभर्मि। एवमेव डॉक्टर रामकेश्वर तिवारी महाभागाः अत्र सारस्वतातिथिरूपे वर्तन्ते। इमे तु अस्मत् अनुजाः भवन्ति, किन्तु व्याख्याने अग्रजाः एव आत्मानं स्थापितवन्तः। इमे भोजपुरी संस्कृतयोः अंतर्संबंधं सोदाहरणं प्रस्तुतवन्तः, अपि च आगामि शोधकार्यार्थं मार्गं दर्शितवन्तः। अतः एतेभ्यो महोदयेभ्यो संस्कृत भारती महेंद्रगढ़ पक्षतः, महर्षि पाणिनि वैदिक विश्वविद्यालय पक्षतः, जाह्नवी शोध पत्रिका पक्षतः, अस्मत् पक्षतश्च धन्यवादान् वितनोमि। एवमेव डूवलपाल महोदयाः भवन्ति। इमे ईश्वरचंद्र विद्यासागर महोदयानां ग्रंथभाषाम् अवलम्ब्य सुष्ठुतया प्रतिपादितवन्तः। अतो एतेभ्यो महोदयेभ्यो संस्कृत भारती महेंद्रगढ़ पक्षतः, महर्षि पाणिनि वैदिक विश्वविद्यालय पक्षतः, जाह्नवी शोध पत्रिका पक्षतः, अस्मत् पक्षतश्च धन्यवादान् वितनोमि। श्रोतारः प्राणभूताः भवन्ति, अतः तेषां विशिष्य तत्रस्थानां गुरुजनानाम् अपि तत्र सन्ति, अग्रजानाम् अपि अग्रजाः अपि सन्ति। एतेषां प्राणभूतानां शुद्धान्तःकरणैः संस्कृत भारती महेंद्रगढ़ पक्षतः, महर्षि पाणिनि वैदिक विश्वविद्यालय पक्षतः, जाह्नवी शोध पत्रिका पक्षतः, अस्मत् पक्षतश्च धन्यवादान् समर्पयामि। एवमेव अस्मत् कार्यकर्तारः ये सन्ति, विशिष्य मदन मोहन महोदयः, रजनी, शिल्पी, शीतल, मनीष, रामसेवक प्रभृतयः, ते एव कार्यक्रमस्यास्य आधारभूताः भवन्ति। अतः तेभ्यो सर्वेभ्यो धन्यवादान् वितनोमि। एवमेव अस्माकं ये मार्गदर्शकाः सन्ति, तेषां कृते अपि संस्कृत भारती महेंद्रगढ़ पक्षतः, जाह्नवी शोध पत्रिका पक्षतः, अस्मत् पक्षतश्च धन्यवादान् समर्पयामि। अन्ते अत्र ये प्रत्यक्ष रूपे ये सहायकाः सन्ति, तेभ्योऽपि धन्यवादान् वितीर्य विरमामि विस्तरभयात्। धन्यवादाः। अन्ते साकल्येन शांति मंत्र पुरस्सरम् अध्यक्षानुमित्या सभायाः संपूर्तिः भविष्यति। अतः सर्वे शांति मंत्र उच्चारणं कुर्युः इति विनिवेदयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित्
दुःखभाग् भवेत्। ओम ॐ शांति शान्तिः शान्तिः शांति। शान्तिः। अत्र अध्यक्षीय अनुमत्या सभेयं सम्पूर्तिं याति। धन्यवादाः।